कर्तुराज्ञया प्राप्यते फलं कर्म किं परं कर्म तज्जडं कृतिमहोदरौ पतनकारणं फलमशाश्वतं गतिनिरोधकम् ईश्वरार्पितं नेच्छया कृतं चित्तशोधकं मुक्तिसाधकं कायवाज्मनः कार्यमुत्तमं पूजनं जपा चिन्तनं क्रमात् जगत ईषधीयुक्तसेवनम् अष्टमूर्तिभ्रो देवपूजनम् उत्तमस्तवारुच्यमं दतः चित्तजञ्जपा ध्यानमुत्तमम् आजदारया स्रोतसासमं सरलचिन्तनं विरलतः परं वेदभावनात् सोऽहमेचसौ भावनाभिधा पावनीमता भावशून्यस भावसुस्थितिः भावना बला भक्तिरुत्तमां हृतस्थले मनः स्वस्थता क्रिया भक्तियोगवो दाच्यनिश्चितं वायुरोदनालीयते मनः जालपक्षिव द्रोधसाधनं चित्तवायुवा चित्रियायुताः शाखयोद्वयी शक्तिमूलका लयविनाशने उभयरोदने लयगतं पुनः भवति नोऽमृतं प्राणबन्धना लीनमानसम् एकचिन्तना नाशमेच्छदः नष्टमानसोत्कृष्णयोगिनः कृच्छमस्ति किं स्वस्तितिं यतः दृश्यवारितं चित्तमात्मनः चित्वदर्शनं तत्त्वदर्शनं मानसन्तु किं मार्गणे कृते नैव मानसं मार्ग आर्जवात् वृत्तयस्त्वहं वृत्तिमाश्रिताः वृत्तयो मनो विद्वहं मनः अहमयं कुतो भवति चिन्वतः ऐव तत्यहं निजविचारणम् अहमिनाशभा जहमहं तया स्फुरति हृच्छयं परमपूर्णसत् इदमहं पदाभिक्यमन्वहम् अहमिलेन केवलयसत्तया विग्रहेन्द्रिय प्राणधीतमः नाहमेकसा तज्जडं ह्यसत् सत्त्वभासिका चित्तवेतर सत्तया हि चित्तया ह्यहम् ईषदीवयोर्वेषदीभिधा सत्त्वभावतो वस्तु केवलं वेषहानता सात्मदर्शनम् ईशदर्शनं सात्मरूपतः आत्मसंस्थितिः आत्मदर्शनम् आत्मनिर्दयादात्मनिष्ठता ज्ञानवर्जिता ज्ञानहीनचित् ज्ञानमस्ति किं ज्ञातुमन्तरं किं स्वरूपमे चात्मदर्शने अव्यया भव पूर्णशीत्सुखं बन्धमुक्ततीतं परं सुखं विन्दति हृदि वस्तुदैविकः अहमपेतकं निजविभानकं महदिदं तपो श्रीरमणभागियम् अहमपेतकं निजविभानकं महदिदं तपो श्रीरमणभागियम् श्रीरमणभागियम् कर्तुराज्ञया प्राप्यते फलं
कर्म किं परं कर्म तज्जडम्।